श्रीकुबेराष्टोत्तरसतनामावलिः ॐ कुबेराय नमः ॐ धनदाय नमः ॐ श्रीदाय नमः ॐ राजराजाय नमः ॐ धनेश्वराय नमः ॐ धनलक्ष्मीप्रियतमाय नमः ॐ धनाढ्याय नमः ॐ धनिकप्रियाय नमः ॐ दाक्षिण्याय नमः ॐ धर्मनिरताय नमः ॐ दयावन्ताय नमः ॐ दृढव्रताय नमः ॐ दिलक्ष्मणसम्पन्नाय नमः ॐ दीनार्तिजनरक्षकाय नमः ॐ धान्यलक्ष्मीसमाराध्याय नमः ॐ धैर्यलक्ष्मीविराजिताय नमः ॐ दयारूपाय नमः ॐ धर्मबुद्धये नमः ॐ धर्मसंरक्षणोत्सकाय नमः ॐ निधीश्वराय नमः ॐ निरालम्बाय नमः ॐ निधीनां परिपालकाय नमः ॐ नियन्त्रे नमः ॐ निर्गुणाकाराय नमः ॐ निष्कामाय नमः ॐ निरुपद्रवाय नमः ॐ नवनागसमाराध्याय नमः ॐ नवसंख्याप्रवर्तकाय नमः ॐ मान्याय नमः ॐ चैत्ररथादीशाय नमः ॐ महागुणगणान्विताय नमः ॐ याज्ञिकाय नमः ॐ यजनासक्ताय नमः ॐ यज्ञभुगे नमः ॐ यज्ञरक्षकाय नमः ॐ राजचन्द्राय नमः ॐ रमाधीसाय नमः ॐ रञ्जना नमः ॐ राजपूजिताय नमः ॐ विचित्रवस्त्रवेषणाय नमः ॐ वियत्कमनमानसाय नमः ॐ विजयाय नमः ॐ विमलाय नमः ॐ वन्द्याय नमः ॐ वन्दार्भजनवत्सलाय नमः ॐ विरूपाक्षप्रियतमाय नमः ॐ विरागिणे नमः ॐ विश्वतोमुखाय नमः ॐ सर्वव्याप्ताय नमः ॐ सदानन्दाय नमः ॐ सर्वशक्तिसमन्विताय नमः ॐ सौम्यादानरताय नमः ॐ सौम्याय नमः ॐ सर्वमाधानिवारकाय नमः ॐ सुप्रीताय नमः ॐ सुसुलभाय नमः ॐ सुषमाय नमः ॐ सर्वकार्याधुरन्धराय नमः ॐ सामगानप्रियाय नमः ॐ साक्षात्कृताय नमः ॐ विभवश्रीविराजिताय नमः ॐ अश्ववाहनसम्प्रीताय नमः ॐ अखिलाण्डप्रवर्तकाय नमः ॐ अव्ययाय नमः ॐ अर्चनसम्प्रीताय नमः ॐ अमृतास्वादनप्रियाय नमः ॐ अलकापुरसंवासाय नमः ॐ अहङ्कारविवर्जिताय नमः ॐ उदारबुद्धये नमः ॐ रुद्धामवैभवाय नमः ॐ नरवाहनाय नमः ॐ किन्नरेय नमः ॐ वैश्रवणाय नमः ॐ कालचक्रप्रवर्तकाय नमः ॐ अष्टलक्ष्मीसमायुक्ताय नमः ॐ अप्रान्तमलविग्रहाय नमः ॐ लोकाराध्याय नमः ॐ लोकपालाय नमः ॐ लोकवन्द्याय नमः ॐ सुलक्षणाय नमः ॐ सुलभाय नमः ॐ सुभगाय नमः ॐ शुद्धाय नमः ॐ शङ्कराराधनप्रियाय नमः ॐ शान्ताय नमः ॐ शुद्धगुण्योपेताय नमः ॐ शाताय नमः ॐ शुद्धविग्रहाय नमः ॐ सर्वागमज्ञाय नमः ॐ सुमतये नमः ं सर्ववेदेवगणार्चकाय नमः ॐ शङ्खहस्तधराय नमः ॐ श्रीमते नमः ॐ परञ्ज्योतिष्ये नमः ॐ परात्पराय नमः ॐ समाधिगुणसम्पन्नाय नमः ॐ शरण्याय नमः ॐ दीनवत्सलाय नमः ॐ परोपकारिणे नमः ॐ पापज्ञाय नमः ॐ तरुणादित्यसन्निभाय नमः ॐ दान्ताय नमः ॐ सर्वगुणोपेताय नमः ॐ सुरेन्द्रसमवैभवाय नमः ॐ विश्वख्याताय नमः ॐ वीतभयाय नमः ॐ ॐ अनन्तानन्तसौख नमः ॐ वित्तेश्वराय नमः इति श्रीकुबेरष्टोत्तरशतनामावलि